शीतरूरौ हतः शीतरूराविति शीतरूरौ हतस्ताभ्याम् ताभ्यामेनम् अभ्यनयत् अनयत्तस्मात् जञ्जभ्यमानादग्निशोमौ निः अग्निशोमावित्यग्निसोमौ निरक्रामताम् अक्रामताम् प्राणापानौ वै प्राणापानाविति प्राणापानौ वा एनम् तदजहिताम् प्राणो वै प्राण इति प्राणः वै दक्षोपानः अपानः क्रतुः अपान इत्यपानः जञ्जभ्यमानो ब्रूयान्मयि दक्षक्रतु इति दक्षक्रतु इति प्राणापानौ प्राणापानावेव प्राणापानाविति प्राणापानौ आत्मन् धत्ते सर्वमायुः आयुरेति सः स देवता वृत्रान्निरुहूय वार्त्रघ्नम् निरुहूयेति निहूय वार्त्रघ्नगुं हविः वार्त्रघ्नमिति वार्त्रघ्नम् हविः पूर्णमासे निः पूर्णमास इति पूर्णमासे निरवपत् अवपद्घ्नन्ति वै वा एनम् पूर्णमासे पूर्णमास इति पूर्णमासे अमावास्यायाम् प्याययन्ति अमावास्यायामित्यमावास्यायाम् प्याययन्ति तस्माद्वार्त्रघ्ने पूर्णमासे वार्त्रघ्नी इति वार्त्रघ्नी पूर्णमासेनो पूर्णमास इति पूर्णमासे उच्येते बृहन्वती उच्येते इत्युच्येते बृहन्वती अमावास्यायाम् बृहन्वती इति बृहन्वती अमावास्यायाम् तत् अमावास्यायामित्यमावास्यायाम् तत्सग्रस्थाप्य वार्त्रघ्नम् सग्रस्थाप्येति संस्थाप्य वार्त्रघ्नगुं हविः वार्त्रघ्नमिति वार्त्रघ्नम् हविर्वज्रम्
वज्रमादाय आदाय पुनः आदायेत्यादाय पुनरभि अभ्यायत आयतते ते अब्रूताम् ते इति ते अब्रूताम् द्यावा पृथिवी मा द्यावा पृथिवी इति द्यावा पृथिवी मा हारावयोः आवयोर्वै वै श्रितः श्रित इति ते अब्रूताम् ते इति ते अब्रूताम् वरम् वृणावहै नक्षत्रविहिताहम् नक्षत्रविहितेति नक्षत्रविहिता असानीति इत्यसौ अब्रवीत् चित्रविहिताहम् चित्रविहितेति चित्रविहिता अहमिति इयम् नक्षत्रविहितासौ नक्षत्रविहितेति नक्षत्रविहिता असौ चित्रविहितेयम् चित्रविहितेति चित्रविहिता इयं य एवं द्यावा पृथिव्योर्वरम् द्यावा पृथिव्योरिति द्यावा पृथिव्योः वरम् वेदा एनम् वरो गच्छति सः स आभ्यामेव प्रसूतः प्रसूत इन्द्रः प्रसूत इति प्रसूतः इन्द्रो वृत्रमहन् अहन्ते ते देवाः वृत्रगुं हत्वाग्निशोमौ अग्निशोमावब्रुवन् अग्निशोमावित्यग्नि सोमौ अब्रुवन् हव्यन्नः नो वहतमिति तौ अपतेजसौ वै अपतेजसा विद्यपतेजसौ वैत्यौ वृत्रे वैत्ययोः त्ययोस्तेजः तेज इति ते ब्रुवन् अब्रुवन् कः क अच्छैति इति गौरिति इत्यब्रुवन् अब्रुवन् गौर्वाव सर्वस्य मित्रमिति इति सा अब्रवीद्वरम् वृणै मय्येव सदा
सतो भयेन उभयेन भुनजाध्वै भुनजाध्वा इति तद्गौः गौरा आहरत् गवि सता सतो भयेन उभयेन भुञ्जत एतद्वै वा अग्नेस्तेजः तेजो यद्घृतमेतत् सोमस्य यत्पयः पयो यः य अग्निशोमयोस्तेजः अग्निशोमयोरित्यग्नि सोमयोः तेजो वेद तेजस्व्येव भवति ब्रह्मवादिनो वदन्ति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति किन्देवत्यम् पौर्णमासम् किन्देवत्यमिति किम् देवत्यम् पौर्णमासमिति पौर्णमासम् इति प्राजापत्यमिति इति तेनेन्द्रम् इन्द्रम् ज्येष्ठम् पुत्रम् निरवासाय यदिति निः अवासाय यत् इति तस्मात् ज्येष्ठम् पुत्रम् धनेन निरवसाययन्तीति निः अवसाययन्ति इन्द्रम् वृत्रम् जघ्निवागुंसम् मृधोभिप्रावेपन्त अवेपन्तसः स एतम् वैमृधम् पूर्णमासेनु निर्वाप्यम् पूर्णमास इति पूर्णमासे अनुनिर्वाप्यमपश्यत् निर्वाप्यम् अपश्यत्तम् तन्निः निरवपत् अवपत्तेन तेन वै सः समृद्धः अहत यद्वै मृधः पूर्णमासेनु निर्वाप्यः पूर्णमास इति पूर्णमासे अनुनिर्वाप्यो भवति अनुनिर्वाप्य इत्यनु निर्वाप्यः भवति मृधः मृध एव तेन यजमानोप अपहते हत इन्द्रः इन्द्रो वृत्रगो हत्वा देवताभिश्च इन्द्रियेण च
व्यार्ध्यत आर्ध्यत सः स एतमाग्नेयम् आग्नेयमष्टाकपालम् अष्टाकपालममावास्यायाम् अष्टाकपालमित्यष्टाकपालम् अमावास्यायामपश्यत् अमावास्यायामित्यमावास्यायाम् अपश्यदैन्द्रम् ऐन्द्रम् दधितम् तन्निः निरवपत् अवपत्तेन तेन वै सः स देवताः देवताश्च चेन्द्रियम् इन्द्रियम् चाव अवारुन्ध अरुन्धयत् यदाग्नेयः आग्नेयोऽष्टाकपालः अष्टाकपालोऽमावास्यायाम् अष्टाकपाल इत्यष्टाकपालः अमावास्यायाम् भवति अमावास्यायामित्यमावास्यायाम् भवत्यैन्द्रम् ऐन्द्रम् दधि देवताः देवताश्च चैव एव तेनेन्द्रियम् इन्द्रियम् च यजमानः यजमानो वा अवरुन्धे रुन्ध इन्द्रस्य वृत्रम् जघ्नुषः जघ्नुष इन्द्रियम् वीर्यम् पृथिवीमनो व्यार्च्छत् आर्च्छत्तत् तदोषधयः ओषधयो वीरुधो भवन् अभवन् सः स प्रजापतिमिति प्रजापतिम् उपाधावत् अधावद्वृत्रम् मे जघ्नुषः जघ्नुष इन्द्रियम् वीर्यम् पृथिवीमनो व्यारत् आरत्तत् तदोषधयः ओषधयो वीरुधो भूवन् अभूवन्निति सः स प्रजापतिः पशून् प्रजापतिरिति प्रजापतिः एतदस्मै सन्नयत नयतेति इति तत्पशवः ओषधीभ्य इत्योषधीभ्यः आत्मन् समनयन् अनयन् तत्प्रति प्रत्यदुहन् यत् समनयन् तत् समनयन्निति अनयन् तत्सान्नाय्यस्य सान्नाय्यत्वम् सान्नाय्यस्येति सान्नाय्यत्वम् यत् सान्नाय्यत्वमिति सान्नाय्यत्वम् यत् प्रत्यदुहन्
प्रत्यदुहन्तत् प्रत्यदुहन्निति प्रति अदुहन् तत्प्रतिधुषः प्रतिधुषः प्रतिधुत्वम् प्रतिधुष इति प्रतिधुषः प्रतिधुक्त्वगुंसम् प्रतिधुक्त्वमिति प्रतिधुक्त्वम् समनैषुः अनैषुः प्रति प्रत्यधुक्षन् अधुक्षन्न न तु मयि श्रयते श्रयत इति इत्यब्रवीत् अब्रवीदेतत् एतदस्मै अस्मै श्रुतं कुरुता कुरुतेति इत्यब्रवीत् अब्रवीत्तत् तदस्मै अस्मै श्रुतमकुर्वन् अकुर्वन्निन्द्रियम् इन्द्रियम् भावास्मिन् अस्मिन् वीर्यम् तदश्रयन् अश्रयन् तच्छ्रुतस्य श्रुतत्वम् श्रुतत्वगुंसम् श्रुतत्वमिति श्रुतत्वम् समनैषुः अनैषुः प्रति प्रत्यधुक्षन् अधुक्षन् श्रुतमक्रन् अक्रन्न न तु धिनोति धिनोतीति इत्यब्रवीत् अब्रवीदेतत् अस्मै दधि कुरुता कुरुतेति इत्यब्रवीत् अब्रवीत्तत् अस्मै दध्य कुर्वन् अकुर्वन् एनमधिनोत् तद्दध्नः दध्नो दधित्वम् ब्रह्मवादिनः दधित्वमिति दधित्वम् ब्रह्मवादिनो वदन्ति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति दध्नः पूर्वस्य अवदेयम् दधि अवदेयमित्यवदेयम् दधिः हि पूर्वम् क्रियत इति इत्यनादृत्य तत् अनादृत्येत्यनादृत्य तच्छ्रुतस्यैव एव पूर्वस्य अवध्येत् द्येदिन्द्रियम् इन्द्रियमेव अस्मिन् वीर्यग् श्रित्वा दध्नोपरिष्टाद्धिनोति यथा पूर्वमिति यथा पूर्वम् उपैति एति यत्पूतिकैर्वा पर्णवल्कैरिति पर्णवल्कैः आतङ्स्यात् सौम्यम् आतङ्स्यादित्यातङ्स्यात् सौम्यम् तद्यत् राक्षसम् तद्यत् यत्तण्डुलैर्वैश्वदेवम्
वैश्वदेवं तत् वैश्वदेवमिति वैश्वदेवं तद्यत् यदातञ्चनेन आतञ्चनेन मानुषम् आतञ्चनेनेत्यातञ्चनेन मानुषं तत् तद्यत् यद्दध्ना दध्ना तत् तत्सेन्द्रं सेन्द्रं दध्ना सेन्द्रमिति स इन्द्रं दध्ना तनक्ति आतनक्ति तनक्ति सेन्द्रत्वाय सेन्द्रत्वायाग्निहोत्रोच्छेषणम् सेन्द्रत्वायेति सेन्द्रत्वाय अग्निहोत्रोच्छेषणमभ्यातनक्ति अग्निहोत्रोच्छेषणमित्यग्निहोत्र उच्छेषणम् अभ्यातनक्ति यज्ञस्य अभ्यातनक्तीत्यभि आतनक्ति यज्ञस्य सन्तत्यै सन्तत्या इन्द्रः सन्तत्या इति सन्तत्यै इन्द्रो वृत्रम् वृत्रगो हत्वा हत्वा पराम् परावतम् परावतमगच्छत् परावतमिति परावतम् अगच्छदप अपाराधम् अराधमिति इति मन्यमानः मन्यमानस्तम् तम् देवताः देवताः प्रैषमैच्छन् प्रैषमिति प्रएषम् ऐच्छन् सः सोऽब्रवीत् अब्रवीत् प्रजापतिः प्रजापतिर्यः प्रजापतिरिति प्रजापतिः यः प्रथमः प्रथमोऽनुविन्दति अनुविन्दति तस्य अनुविन्दतीत्यनुविन्दति तस्य प्रथमं भागधेयम् भागधेयमिति भागधेयम् इति तं पितरः पितरो अन्वविन्दन् अविन्दन् तस्मात् पितृभ्यः पूर्वेद्युः पितृभ्य इति पितृभ्यः पूर्वेद्युः क्रियते सः अमावास्याम् प्रति अमावास्यामित्यमावास्याम् प्रत्या अगच्छत् तं देवा समगच्छन्त वैनः नोऽद्य अद्य वसु वसतीति इतीन्द्रः इन्द्रो हि देवानां वसु तदमावास्याया अमावास्याया इत्यमावास्यायाः अमावास्यत्वं ब्रह्मवादिनः अमावास्यत्वमित्यमावास्यात्वं ब्रह्मवादिनो वदन्ति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति किं देवत्यगुंसान्नाय्यम् किं देवत्यमिति किं देवत्यम्
सान्नाय्यमिति सान्नाय्यमिति सान्नाय्यम् इति वैश्वदेवम् वैश्वदेवमिति वैश्वदेवमिति वैश्वदेवम् इति ब्रूयात् ब्रूयाद् विश्वे विश्वे हि तत् तद्देवाः देवा भागधेयम् भागधेयमभि भागधेयमिति भागधेयम् अभिसमगच्छन्त समगच्छन्तेति समगच्छन्तेति समगच्छन्त इत्यथो अथो खलु अथो इत्यथो खल्वैन्द्रम् ऐन्द्रमिति इत्येव एव ब्रूयात् ब्रूयादिन्द्रम् इन्द्रम् वावते ते तत् तद्भिषज्यन्तः भिषज्यन्तोभि समगच्छन्त अगच्छन्तेति इति ब्रह्मवादिनो वदन्ति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति सः स तु त्वयि वैदर्शपूर्णमासौ दर्शपूर्णमासौ यजेत दर्शपूर्णमासा विदर्श पूर्णमासौ यजेत यः य एनौ सेन्द्रौ सेन्द्रौ यजेत सेन्द्राविदिशा इन्द्रौ यजेतेति इति वै मृधः पूर्णमासे पूर्णमासेनु निर्वाप्यः पूर्णमास इति पूर्णमासे अनुनिर्वाप्यो भवति अनुनिर्वाप्य इत्यनु निर्वाप्यः भवति तेन पूर्णमासः पूर्णमासस्येन्द्रः पूर्णमास इति पूर्णमासः सेन्द्र ऐन्द्रम् सेन्द्र इति स इन्द्रः ऐन्द्रम् दध्यमावास्यायाम् अमावास्यायाम् तेन अमावास्यायामित्यमावास्यायाम् तेनामावास्या अमावास्यासेन्द्रा अमावास्येत्यमावास्या सेन्द्रायः सेन्द्रेति स इन्द्राः य एवं विद्वान् दर्शपूर्णमासौ यजते दर्शपूर्णमासा विदर्श पूर्णमासौ यजते सेन्द्रौ सेन्द्रावेव सेन्द्राविदिशा इन्द्रौ एवैनौ यजते यजते श्वश्वः श्वस्वोऽस्मै श्वस्व इति श्वः श्वः अस्मा ईदानाय वसीयः वसीयो भवति देवा वै यज्ञे कुर्वत अकुर्वत तदसुराः असुरा अकुर्वत ते देवा एतामिष्टिम्
दृष्टिमपश्यन् अपश्यन्नाज्ञा वैष्णवम् आज्ञा वैष्णवमेकादशकपालम् आज्ञा वैष्णवमित्याज्ञा वैष्णवम् एकादशकपालगुं सरस्वत्यै एकादशकपालमित्येकादशकपालम् सरस्वत्यै चरुं सरस्वते सरस्वते चरुं ताम् पौर्णमासगुं सर्गस्थाप्य पौर्णमासमिति पौर्णमासम् सर्गस्थाप्यादो सर्गस्थाप्येति संस्थाप्य अनुनिः निरवपन् अवपन्ततः ततो देवाः अभवन् परासुराः असुरायः यो भ्रातृव्यवान् स्यात् भ्रातृव्यवानिति भ्रातृव्यवान् स्यात् सः स पौर्णमासगुं सर्गस्थाप्य पौर्णमासमिति पौर्णमासम् सर्गस्थाप्यैताम् सर्गस्थाप्येति संस्थाप्य इष्टिमनु अनुनिः निर्वपेत् पौर्णमासेनैव पौर्णमासेनेति पौर्णमासेन एव वज्रम् भ्रातृव्याय प्रहृत्याज्ञा वैष्णवेन प्रहृत्येति प्रहृत्या आज्ञा वैष्णवेन देवताः आज्ञा वैष्णवेनेत्याज्ञा वैष्णवेन देवताश्च च यज्ञम् च भ्रातृव्यस्य वृन्दे मिथुनान् पशून् सारस्वताभ्याम् यावदेव अस्ति तत्सर्वम् वृन्दे पौर्णमासीमेव पौर्णमासीमिति पौर्णमासीम् एव यजेत भ्रातृव्यवानिति भ्रातृव्यवान् नामावास्यायाम् अमावास्यागुं हत्वा अमावास्यामित्यमावास्या हत्वा भ्रातृव्यन्न आप्याययति साकम् प्रस्थायीयेन यजेत साकम् प्रस्थायीयेनेति साकम् प्रस्थायीयेन यजेत पशुकामो यस्मै पशुकाम इति पशुकामः यस्मै वै वा अल्पेनाहरन्ति आहरन्तीत्याहरन्ति आत्मना तृप्यते
नान्यस्मै अन्यस्मै ददाति ददाति यस्मै यस्मै महता महता तृप्यते तृप्यत्यात्मना आत्मना ददाति ददात्यन्यस्मै अन्यस्मै महता महता पूर्णगुं होतव्यम् होतव्यम् तृप्तः तृप्त एवैनम् एनमिन्द्रः इन्द्रः प्रजया प्रजया पशुभिः प्रजयेति प्रजया पशुभिस्तर्पयति पशुभिरिति पशुभिः तर्पयति दारुपात्रेण दारुपात्रेण जुहोति दारुपात्रेणेति दारुपात्रेण जुहोति न हि मृण्मयम् मृण्मयमाहुतिम् मृण्मयमिति मृद्मयम् आहुतिमानसे आहुतिमित्याहुतिम् आनश औदुम्बरम् औदुम्बरम् भवति श्रियः कान्ताय कल्याण निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् हरिः ओम्। Oh